प्रथमखण्डः नारायणात् सर्वचेतना चेतनजन्म ॐ अथ पुरुषो हवै नारायणो कामयत प्रजाः सिदेयेते नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते एतद्वेदशिरोधीते द्वितीयकर्णः नारायणस्य सर्वात्मत्वम् ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः ऋषश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदग्धो सर्वं यद्भूतं यच्च भव्यं निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतद् यजुर्वेदशिरोधीते तृतीयखण्डः नारायणाष्टाक्षरमन्त्रः ॐ इत्यग्रेयाहरे नम इति पश्चात् नारायणायेत्युपरिष्टात् ॐ इत्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येते अनपभ्रुवः सर्वमायुरेते विन्दते प्राजापत्यघो रायस्पोषं गापत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति य एवं वेद एतत् सामवेदशिरोधीते ॐ नमो नारायणाय चतुर्थखण्डः नारायणप्रणवः प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति तानेकदा समभरत्तदेकगोमिते यमुक्त्वा मुच्यते योगे जन्म संसारबन्धनात्
यस्विनावदेतमस्तु